श्री वक्रतुंड स्तुतिः। श्री गणेशाय नमः। देवर्ष ऊचुः सदा ब्रह्मभूतं विकारादिहीनं विकारादिभूतं महेशादिवन्द्यम् अपार स्वरूपं स्वसंमेध्यमेकं नमामः सदा वक्रतुण्डं भजामः। अजं निर्विकल्पं कलाकालहीनं हृदिस्थं सदा साक्षिरूपं परेशं जनज्ञानकारं प्रकाशैर्विहीनं नमामः सदा वक्रतुण्डं भजामः। अनन्तं स्वरूपं सदानन्दकन्दं प्रकाशस्वरूपं सदा सर्वगमतं अनादिं गुणादिं गुणाधारभूतं नमामः सदा वक्रतुण्डं भजामः। धरावायुतेजोमयं तोयभावं सदाकाशरूपं महाभूतसस्तं अहङ्कारधारं तमोमात्रसस्तं नमामः सदा वक्रतुण्डं भजामः। रवि प्राण विष्णु प्रचेतो यमेश विधातृष्विवैश्वानरेन्द्र प्रकाशं दिशाम्बोधकं सर्वदेवाधिरूपं नमामः सदा वक्रतुण्डं भजामः। उपस्थौ गुत्तीषणं शतप्रकाशं कराङ्घ्रिस्वरूपं कृतघाणजीवं गुदस्तं श्रुतिस्तं महाख प्रकाशं नमामः सदा वक्रतुण्डं भजामः। रजोरूप सृष्टि प्रकाशं विदीहं त्वं सदा पालने केशवं स्तौ संस्थं तमोरूपधारं हरं संहरं तं नमामः सदा वक्रतुण्डं भजामः। दिशाधिस्वरूपं सदा सास्वरूपं ग्रहादि प्रकाशं ध्रुवान्दिं खगस्तम् अनन्तोडुरूपं तदाकारहीनं नमामः सदा वक्रतुण्डं भजामः। महत्तत्त्वरूपं प्रधानस्वरूपं अहङ्कारधारं त्रिबोधकारं अनाद्यन्तमाधं तदाधारपुच्छं नमामः सदा वक्रतुण्डं भजामः। सदा कर्मधारः फले स्वर्गदं तम् अकर्म प्रकाशेन मुक्तिप्रदं तं विकर्मादीनायताना आधारभूतं नमामः सदा वक्रतुण्डं भजामः। अलोभस्वरूपं सदा लोभधारं जनज्ञानकारं जनाधीशपालं नृणाणां सिद्धिदं मानवं माधवस्तं नमामः सदा वक्रतुण्डं भजामः। लतावृक्षरूपं सदा पक्षिरूपं धनादिप्रकाशं सदा धान्यरूपं प्रसूपुत्रपौत्रार्थिनानास्वरूपं नमामः सदा वक्रतुण्डं भजामः। खगेशस्वरूपं प्रसादि प्रशस्तं मृगेन्द्रादिबोधं मृगेन्द्रस्वरूपं धराधार हेमान्द्रिमेरुस्वरूपं नमामः सदा वक्रतुण्डं भजामः। सुवर्णादिधातुस्तसद्रङ्गसनस्तं समुद्रादिमेघस्वरूपं जलस्थं जले जन्तुमत्स्यादिनानाविभेदं नमामः सदा वक्रतुण्डं भजामः। सदा शेषनागादिनागस्वरूपं सदा नागभूषं च लीलाकरं तः सुरारिस्वरूपं च दैत्यादिभूतं नमामः सदा वक्रतुण्डं भजामः। परं पाशधारं सदा भक्तपोषं महापौरुषं मायिनं सिंहसनस्तं चतुर्बाहुधारं सदा विघ्ननाशं नमामः सदा वक्रतुण्डं भजामः। गणेशं गणेशादिवन्द्यं सुरेशं परं सर्वपूज्यं सुबोधादिगम्यं महावाक्यवेदान्तवेद्यं परेशं नमामः सदा वक्रतुण्डं भजामः। अनन्तावतारः सदा पालयन्तं स्वधर्मादिसनस्तं जनं कारयन्तं सुरैर्दैत्यपैर्वन्द्यमेकं समं त्वां नमामः सदा वक्रतुण्डं भजामः। तव्यानाशितोऽयं महादैत्यभूपः सुशान्ते धरोऽयं करस्तेन विश्वम् अखण्ड प्रहर्षेण युक्तं च तं वै नमामः सदा वक्रतुण्डं भजामः। न विन्द्यन्ति यं वेद वेदज्ञमर्त्या न विन्द्यन्ति यं शास्त्र शास्त्राज्ञ भूपा न विन्द्यन्ति यं योग योगीशकाध्या नमामः सदा वक्रतुण्डं भजामः। न वेदा विदुर्यं च देवेन्द्रमुख्या न योगिर्मुनीन्द्रा वयं किमिस्तुमस्य तथा अपि स्वबुद्ध्या स्तुतं वक्रतुण्डं नमामः सदा वक्रतुण्डं भजामः। एवं स्तुत्वा वक्रतुण्डं स्थिता देवर्ष प्रभो बद्धाञ्जलिपुटा सर्वे तूष्णीं भावेन मादनः देवानां च मुनीनां च स्तुतिं श्रुत्वा गजाननः उवाच तान् प्रसन्नात्मा
हर्षयन् वचनं महत्। वक्रतुण्ड उवाच शृणुध्वं मुनवः सर्वे देवा वै वचनं महत्। भवत्कृतमिदं स्तोत्रं मत्प्रीतेर्वर्धनं भवेत्। अनेन स्तोति यो नित्यं मां तस्य परिपूरये। भोगान्नानाविधां चैव पुत्रपौत्रादिसम्पदः यं यमिच्छति तं तं च दास्येऽहं नात्र संशयः। भुक्तिमुक्तिप्रदं चैद्य ब्रह्मभूयकरं भवेत्। नानासिद्धिप्रदं चैव हृदि बुद्धिप्रकाशकं। सुरेन्द्रवद्यतां याति यो मां स्तोति तवनेन सह। सहस्रवर्तान्मर्त्यः कारागृहगतं नरं मोच्येनात्र सन्देहो मत्प्रियः सर्वदा भवेत्। अपराधसद्युक्तो यो वैभवति मानवः तस्यापराधसहनं करोमि स्तोत्रपाठतः। एकविंशतिवारं य एकविंशदिनानि वे पठिष्यति सदा तस्मै चिन्तितं प्रददाम्यहम्। एकविंशतिकालोका भवदीर्मर्त्यप्रियात्मकः कृतास्तैर्मां स्वदेवास्तु स्तुत्वा मुनियोऽखिला। तेन विघ्नविहीनाश्च स्वधर्मरुचयस्तथा भविष्यत महाभागा भुक्तिमुक्तिपदास्तथा। वरं ब्रूत महाभागा येषां यन्मनसि स्थितं तदास्यामि न सन्देह स्तोत्र संतोषितोऽहम्। सदा ब्रह्मभूतं विकारादिहीनं विकारादिभूतं महेशादिवन्द्यम्। अपार स्वरूपं स्वस्वं मेध्यमेकं नमामः सदा वक्रतुण्डं भजामः। अजं निर्विकल्पं कलाकालहीनं हृदिस्थं सदा साक्षिरूपं परेशं। जनज्ञानकारं प्रकाशैर्विहीनं नमामः सदा वक्रतुण्डं भजामः। अनन्तं स्वरूपं सदानन्दकन्दं प्रकाशस्वरूपं सदा सर्वगमतं। अनादिं गुणादिं गुणाधारभूतं नमामः सदा वक्रतुण्डं भजामः। धरावायुतेजोमयं तोयभावं सदाकाशरूपं महाभूतसंस्थम्। अहङ्कारधारं तमोमात्रसंस्थं नमामः सदा वक्रतुण्डं भजामः। रविप्राणविष्णुप्रचेतो यमेश विधातृष्विवैश्वानरेन्द्र प्रकाशं। दिशाम्बोधकं सर्वदेवाधिरूपं नमामः सदा वक्रतुण्डं भजामः। उपस्थौ गुत्तीक्षणं शतप्रकाशं कराङ्घ्रिस्वरूपं कृतघाणजिह्वं। गुदस्तं श्रुतिस्तं महाख प्रकाशं नमामः सदा वक्रतुण्डं भजामः। रजोरूपसृष्टिप्रकाशं विदिहं त्वं सदा पालने केशवं स्तौ संस्थं। तमोरूपधारं हरं संहरं तं नमामः सदा वक्रतुण्डं भजामः। दिशाधीशरूपं सदा सास्वरूपं ग्रहादिप्रकाशं ध्रुवान्दिं खगस्थम्। अनन्तोडुरूपं तदाकारहीनं नमामः सदा वक्रतुण्डं भजामः। महत्तत्त्वरूपं प्रधानस्वरूपं अहङ्कारधारं त्रिबोधकारं। अनाद्यन्तमाधं तदाधारपुच्छं नमामः सदा वक्रतुण्डं भजामः। सदा कर्मधारः फले स्वर्गदं तम् अकर्म प्रकाशेन मुक्तिप्रदं तम्। विकर्मादीनायताना आधारभूतं नमामः सदा वक्रतुण्डं भजामः। अलोभस्वरूपं सदा लोभधारं जनज्ञानकारं जनाधीशपालं। नृणाणां सिद्धिदं मानवं माधवस्तं नमामः सदा वक्रतुण्डं भजामः। लतावृक्षरूपं सदा पक्षिरूपं धनादिप्रकाशं सदा धान्यरूपं। प्रसूपुत्रपौत्रार्थिनानास्वरूपं नमामः सदा वक्रतुण्डं भजामः। खगेशस्वरूपं प्रसादि प्रशस्तं मृगेन्द्रादिबोधं मृगेन्द्रस्वरूपं। धराधार हेमाद्रिमेरुस्वरूपं नमामः सदा वक्रतुण्डं भजामः। सुवर्णादिधातुस्तसद्रङ्गसनस्थं समुद्रादिमेघस्वरूपं जलस्थं। जले जन्तुमत्स्यादिनाना विभेदं नमामः सदा वक्रतुण्डं भजामः। सदा शेषनागादिनागस्वरूपं सदा नागभूषं च लीलाकरं तः। सुरारिस्वरूपं च दैत्यादिभूतं नमामः सदा वक्रतुण्डं भजामः। परं पाशधारं सदा भक्तपोषं महापौरुषं मायिनं सिंहसनस्थं। चतुर्बाहुधारं सदा विघ्ननाशं नमामः सदा वक्रतुण्डं भजामः। गणेशं गणेशादिवन्द्यं सुरेशं
परम सर्वपूज्यं सुबोधादिगम्यं महावाक्यवेदान्तवेद्यं परेशं नमामः सदा वक्रतुण्डं भजामः अनन्तावतारः सदा पालयन्तं स्वधर्मादिसनस्तं जनं कारयन्तं सुरैर्दैत्यपैर्वन्ध्यमेकं समं त्वां नमामः सदा वक्रतुण्डं भजामः तव्यानाशितोऽयं महादैत्यभूपः सुशान्ते धरोऽयं करस्तेन विश्वम् अखण्ड प्रहर्षेण युक्तं च तं वै नमामः सदा वक्रतुण्डं भजामः न विन्द्यन्ति यं वेद वेदज्ञमर्त्या न विन्द्यन्ति यं शास्त्र शास्त्राज्ञ भूपा न विन्द्यन्ति यं योग योगीशकाध्या नमामः सदा वक्रतुण्डं भजामः न वेदा विदुर्यं च देवेन्द्रमुख्या न योगैर्मुनीन्द्रा वयं किमिस्तुमस्य तथा अपि स्वबुद्ध्या स्तुतं वक्रतुण्डं नमामः सदा वक्रतुण्डं भजामः एवं स्तुत्वा वक्रतुण्डं स्थिता देवर्ष प्रभो बद्धाञ्जलिपुटा सर्वे तूष्णीं भावेन मादनः देवानां च मुनीनां च स्तुतिं श्रुत्वा गजाननः उवाच तान् प्रसन्नात्मा हर्षयन् वचनं महत् वक्रतुण्ड उवाच शृणुध्वं मुनवः सर्वे देवा वे वचनं महत् भवत्कृतमिदं स्तोत्रं मत्प्रीतेर्वर्धनं भवेत् अनेन स्तोतियो नित्यं मां तस्य परिपूरये भोगान्नानां विधां चैव पुत्रपौत्रादिसम्पदः यं यमिच्छति तं तं च दास्येऽहं नात्र संशयः भुक्तिमुक्तिप्रदं चैद्य ब्रह्म भूयकरं भवेत् नानासिद्धिप्रदं चैव हृदि बुद्धिप्रकाशकं सुरेन्द्रवद्यतां याति यो मां स्तोति तवनेन सह सहस्रवर्तान्मर्त्यः कारागृहगतं नरं मोच्येनात्र सन्देहो मत्प्रियः सर्वदा भवेत् अपराध सद्युक्तो यो वैभवति मानवः तस्यापराधसहनं करोमि स्तोत्रपाठतः एकविंशतिवारं य एकविंशदिनानि वे पठिष्यति सदा तस्मै चिन्तितं प्रददाम्यहम् एकविंशतिकालोका भवदीर्मर्त्यप्रियात्मकः कृतास्तैर्मां स्वदेवास्तु स्तुत्वा मुनियोऽखिला तेन विघ्नविहीनाश्च स्वधर्मरुचयस्तथा भविष्यत महाभागा भुक्तिमुक्तिपदास्तथा वरं ब्रूत महाभागा येषां यन्मनसि स्थितं तदास्यामि न सन्देह स्तोत्र सन्तोषितोऽहम् सदा ब्रह्मभूतं विकारादिहीनं विकारादिभूतं महेशादिवन्द्यम् अपार स्वरूपं स्वस्वं मेध्यमेकं नमामः सदा वक्रतुण्डं भजामः अजं निर्विकल्पं कलाकालहीनं हृदिस्थं सदा साक्षिरूपं परेशं जनज्ञानकारं प्रकाशैर्विहीनं नमामः सदा वक्रतुण्डं भजामः अनन्तं स्वरूपं सदानन्दकन्दं प्रकाशस्वरूपं सदा सर्वगमतं अनादिं गुणादिं गुणाधारभूतं नमामः सदा वक्रतुण्डं भजामः धरावायुतेजोमयं तोयभावं सदाकाशरूपं महाभूतसंस्थं अहङ्कारधारं तमोमात्रसंस्थं नमामः सदा वक्रतुण्डं भजामः रविप्राणविष्णु प्रचेतो यमेश विधातृष्विवैश्वानरेन्द्र प्रकाशं दिशाम्बोधकं सर्वदेवाधिरूपं नमामः सदा वक्रतुण्डं भजामः उपस्थौ गुत्तीषणं शतप्रकाशं कराङ्घ्रिस्वरूपं कृतघाणजीवं गुदस्तं श्रुतिस्तं महाख प्रकाशं नमामः सदा वक्रतुण्डं भजामः प्रजोरूपसृष्टिप्रकाशं विदीहं त्वं सदा पालने केशवं स्तौ संस्थं तमोरूपधारं हरं संहरं तं नमामः सदा वक्रतुण्डं भजामः दिशाधिस्वरूपं सदा सास्वरूपं ग्रहादिप्रकाशं ध्रुवान्दिं खगस्थं अनन्तोडुरूपं तदाकारहीनं नमामः सदा वक्रतुण्डं भजामः महत्तत्त्वरूपं प्रधानस्वरूपम् अहङ्कारधारं त्रिबोधकारम् अनाद्यन्तमाधं तदाधारपुच्छं नमामः सदा वक्रतुण्डं भजामः सदा कर्मधारः फले स्वर्गदं तम् अकर्म प्रकाशेन मुक्तिप्रदं तं विकर्मादीनायताना आधारभूतं नमामः सदा वक्रतुण्डं भजामः अलोभस्वरूपं सदा लोभधारम्
जनज्ञानकारं जनाधीशपालं नृणां सिद्धिदं मानवं माधवस्तं नमामः सदा वक्रतुण्डं भजामः लतावृक्षरूपं सदा पक्षिरूपं धनादिप्रकाशं सदा धान्यरूपं प्रसूपुत्रपौत्रार्थिनानास्वरूपं नमामः सदा वक्रतुण्डं भजामः खगेशस्वरूपं प्रसादि प्रशस्तं मृगेन्द्रादिबोधं मृगेन्द्रस्वरूपं धराधार हेमान्द्रिमेरुस्वरूपं नमामः सदा वक्रतुण्डं भजामः सुवर्णादिधातुस्तसद्रङ्गसनस्तं समुद्रादिमेघस्वरूपं जलस्थं जले जन्तुमत्स्यादिनानाविभेदं नमामः सदा वक्रतुण्डं भजामः सदा शेषनागादिनागस्वरूपं सदा नागभूषं च लीलाकरं तः सुरारिस्वरूपं च दैत्यादिभूतं नमामः सदा वक्रतुण्डं भजामः परं पाशधारं सदा भक्तपोषं महापौरुषं मायिनं सिंहसनस्तं चतुर्बाहुधारं सदा विघ्ननाशं नमामः सदा वक्रतुण्डं भजामः गणेशं गणेशादिवन्द्यं सुरेशं परं सर्वपूज्यं सुबोधादिगम्यं महावाक्यवेदान्तवेद्यं परेशं नमामः सदा वक्रतुण्डं भजामः अनन्तावतारः सदा पालयन्तं स्वधर्मादिसनस्तं जनं कारयन्तं सुरैर्दैत्यपैर्वन्ध्यमेकं समं त्वां नमामः सदा वक्रतुण्डं भजामः तव्यानाशितोऽयं महादैत्यभूपः सुशान्ते धरोऽयं करस्तेन विश्वम् अखण्ड प्रहर्षेण युक्तं च तं वै नमामः सदा वक्रतुण्डं भजामः न विन्द्यन्ति यं वेद वेदज्ञमर्त्या न विन्द्यन्ति यं शास्त्रशास्त्राज्ञ भूपा न विन्द्यन्ति यं योग योगीशकाध्या नमामः सदा वक्रतुण्डं भजामः न वेदा विदुर्यं च देवेन्द्रमुख्या न योगैर्मुनीन्द्रा वयं किमिस्तुमस्य तथा अपि स्वबुद्ध्या स्तुतं वक्रतुण्डं नमामः सदा वक्रतुण्डं भजामः एवं स्तुत्वा वक्रतुण्डं स्थिता देवर्ष प्रभो बद्धाञ्जलिपुटा सर्वे तूष्णीं भावेन मादनः देवानां च मुनीनां च स्तुतिं श्रुत्वा गजाननः उवाच तान् प्रसन्नात्मा हर्षयन् वचनं महत् वक्रतुण्ड उवाच शृणुध्वं मुनवः सर्वे देवा वे वचनं महत् भवत्कृतमिदं स्तोत्रं मत्प्रीतेर्वर्धनं भवेत् अनेन स्तोतियो नित्यं मां तस्य परिपूरये भोगान्नानां विधां चैव पुत्रपौत्रादिसम्पदः यं यमिच्छति तं तं च दास्येऽहं नात्र संशयः भुक्तिमुक्तिप्रदं चैद्य ब्रह्मभूयकरं भवेत् नानासिद्धिप्रदं चैव हृदि बुद्धिप्रकाशकं सुरेन्द्रवद्यतां याति यो मां स्तोति तवनेन सह सहस्रवर्तान्मर्त्यः कारागृहगतं नरं मोच्येनात्र सन्देहो मत्प्रियः सर्वदा भवेत् अपराधसद्युक्तो यो वैभवति मानवः तस्यापराधसहनं करोमि स्तोत्रपाठतः एकविंशतिवारं य एकविंशदिनानि वे पठिष्यति सदा तस्मै चिन्तितं प्रददाम्यहम् एकविंशतिकालोका भवदीर्मृतप्रियात्मकः कृतास्तैर्मां स्वदेवास्तु स्तुत्वा मुनियोऽखिला तेन विघ्नविहीनाश्च स्वधर्मरुचयस्तथा भविष्यत महाभागा भुक्तिमुक्तिपदास्तथा वरं ब्रूत महाभागा येषां यन्मनसि स्थितं तदास्यामि न सन्देह स्तोत्र सन्तोषितोऽहम् सदा ब्रह्मभूतं विकारादिहीनं विकारादिभूतं महेशादिवन्द्यम् अपार स्वरूपं स्वस्वं मेध्यमेकं नमामः सदा वक्रतुण्डं भजामः अजं निर्विकल्पं कलाकालहीनं हृदिस्थं सदा साक्षिरूपं परेशं जनज्ञानकारं प्रकाशैर्विहीनं नमामः सदा वक्रतुण्डं भजामः अनन्तं स्वरूपं सदानन्दकन्दं प्रकाशस्वरूपं सदा सर्वगमतम् अनादिं गुणादिं गुणाधारभूतं नमामः सदा वक्रतुण्डं भजामः धरावायुतेजोमयं तोयभावं सदाकाशरूपं महाभूतसंस्थं अहङ्कारधारं तमोमात्रसंस्थं नमामः सदा वक्रतुण्डं भजामः रवि प्राण विष्णु प्रचेतो यमेश
विधातृष्विवैश्वानरेन्द्र प्रकाशं दिशाम्बोधकं सर्वदेवाधिरूपं नमामहो सदा वक्रतुण्डं भजामः उपस्थौ गुत्तीषणं शतप्रकाशं कराङ्घ्रिस्वरूपं कृतघाणजिह्वं गुदस्तं श्रुतिस्तं महाख प्रकाशं नमामहो सदा वक्रतुण्डं भजामः रजोरूपसृष्टिप्रकाशं विदिहं त्वं सदा पालने केशवं स्तौ संस्थं तमोरूपधारं हरं संहरं तं नमामहो सदा वक्रतुण्डं भजामः दिशाधिस्वरूपं सदा सास्वरूपं ग्रहादिप्रकाशं ध्रुवान्दिं खगस्थम् अनन्तोडुरूपं तदाकारहीनं नमामहो सदा वक्रतुण्डं भजामः महत्तत्त्वरूपं प्रधानस्वरूपम् अहङ्कारधारं त्रिबोधकारम् अनाद्यन्तमाधं तदाधारपुच्छं नमामहो सदा वक्रतुण्डं भजामः सदा कर्मधारः फले स्वर्गदं तम् अकर्म प्रकाशेन मुक्तिप्रदं तं विकर्मादीनायताना आधारभूतं नमामहो सदा वक्रतुण्डं भजामः अलोभस्वरूपं सदा लोभधारं जनज्ञानकारं जनाधीशपालं नृणां सिद्धिदं मानवं माधवस्तं नमामहो सदा वक्रतुण्डं भजामः लतावृक्षरूपं सदा पक्षिरूपं धनादिप्रकाशं सदा धान्यरूपं प्रसूपुत्रपौत्रार्थिनानास्वरूपं नमामहो सदा वक्रतुण्डं भजामः खगेशस्वरूपं प्रसादि प्रशस्तं मृगेन्द्रादिबोधं मृगेन्द्रस्वरूपं धराधार हेमान्द्रिमेरुस्वरूपं नमामहो सदा वक्रतुण्डं भजामः सुवर्णादिधातुस्तसद्रङ्गसनस्थं समुद्रादिमेघस्वरूपं जलस्थं जले जन्तुमत्स्यादिनानाविभेदं नमामहो सदा वक्रतुण्डं भजामः सदा शेषनागादिनागस्वरूपं सदा नागभूषं च लीलाकरं तः सुरारिस्वरूपं च दैत्यादिभूतं नमामहो सदा वक्रतुण्डं भजामः परं पाशधारं सदा भक्तपोषं महापौरुषं मायिनं सिंहसनस्थं चतुर्बाहुधारं सदा विघ्ननाशं नमामहो सदा वक्रतुण्डं भजामः गणेशं गणेशादिवन्द्यं सुरेशं परं सर्वपूज्यं सुबोधादिगम्यं महावाक्यवेदान्तवेद्यं परेशं नमामहो सदा वक्रतुण्डं भजामः अनन्तावतारः सदा पालयन्तं स्वधर्मादिसनस्थं जनं कारयन्तं सुरैर्दैत्यपैर्वन्ध्यमेकं समं त्वां नमामहो सदा वक्रतुण्डं भजामः तव्यानाशितोऽयं महादैत्यभूपः सुशान्ते धरोऽयं करस्तेन विश्वम् अखण्ड प्रहर्षेण युक्तं च तं वै नमामहो सदा वक्रतुण्डं भजामः न विन्द्यन्ति यं वेद वेदज्ञमर्त्या न विन्द्यन्ति यं शास्त्र शास्त्राज्ञ भूपा न विन्द्यन्ति यं योग योगीशकाध्या नमामहो सदा वक्रतुण्डं भजामः न वेदा विदुर्यं च देवेन्द्रमुख्या न योगिर्मुनीन्द्रा वयं किमिस्तुमस्य तथा अपि स्वबुद्ध्या स्तुतं वक्रतुण्डं नमामहो सदा वक्रतुण्डं भजामः एवं स्तुत्वा वक्रतुण्डं स्थिता देवर्ष प्रभो बद्धाञ्जलिपुटा सर्वे तूष्णीं भावेन मादनः देवानां च मुनीनां च स्तुतिं श्रुत्वा गजाननः उवाच तान् प्रसन्नात्मा हर्षयन् वचनं महत् वक्रतुण्ड उवाच शृणुध्वं मुनवः सर्वे देवा वे वचनं महत् भवत्कृतमिदं स्तोत्रं मत्प्रीतेर्वर्धनं भवेत् अनेन स्तोतियो नित्यं मां तस्य परिपूरये भोगान्नानाविधां चैव पुत्रपौत्रादिसम्पदः यं यमिच्छति तं तं च दास्येऽहं नात्र संशयः भुक्तिमुक्तिप्रदं चैद्य ब्रह्मभूयकरं भवेत् नानासिद्धिप्रदं चैव हृदि बुद्धिप्रकाशकं सुरेन्द्रवद्यतां याति यो मां स्तोति तवनेन सह सहस्रवर्तान्मर्त्यः कारागृहगतं नरं मोच्येनात्र सन्देहो मत्प्रियः सर्वदा भवेत् अपराधसद्युक्तो यो वैभवति मानवः तस्यापराधसहनं करोमि स्तोत्रपाठतः एकविंशतिवारं य एकविंशदिनानि वे पठिष्यति सदा तस्मै चिन्तितं प्रददाम्यहम्
एकविंशतिकालोका भवदीर्मृतप्रियात्मकः कृतास्तैर्मां स्वदेवास्तु स्तुत्वा मुनियोऽखिला तेन विघ्नविहीनाश्च स्वधर्मरुचयस्तथा भविष्यत महाभागा भुक्तिमुक्तिपदास्तथा वरं ब्रूत महाभागा येषां यन्मनसि स्थितं तदास्यामि न सन्देह स्तोत्र संतोषितोऽहम् सदा ब्रह्मभूतं विकारादिहीनं विकारादिभूतं महेशादिवन्द्यम् अपार स्वरूपं स्वस्वं मेध्यमेकं नमामः सदा वक्रतुण्डं भजामः अजं निर्विकल्पं कलाकालहीनं हृदिस्थं सदा साक्षिरूपं परेशं जनज्ञानकारं प्रकाशैर्विहीनं नमामः सदा वक्रतुण्डं भजामः अनन्तं स्वरूपं सदानन्दकन्दं प्रकाशस्वरूपं सदा सर्वगमतं अनादिं गुणादिं गुणाधारभूतं नमामः सदा वक्रतुण्डं भजामः धरावायुतेजोमयं तोयभावं सदाकाशरूपं महाभूतसंस्थं अहङ्कारधारं तमोमात्रसंस्थं नमामः सदा वक्रतुण्डं भजामः रविप्राणविष्णु प्रचेतो यमेश विधातृष्विवैश्वानरेन्द्र प्रकाशं दिशाम्बोधकं सर्वदेवाधिरूपं नमामः सदा वक्रतुण्डं भजामः उपस्थौ गुत्तीषणं शतप्रकाशं कराङ्घ्रिस्वरूपं कृतघाणजिह्वं गुदस्तं श्रुतिस्थं महाख प्रकाशं नमामः सदा वक्रतुण्डं भजामः रजोरूपसृष्टिप्रकाशं विदीहं त्वं सदा पालने केशवं स्तौ संस्थं तमोरूपधारं हरं संहरं तं नमामः सदा वक्रतुण्डं भजामः दिशाधिस्वरूपं सदा सास्वरूपं ग्रहादिप्रकाशं ध्रुवान्दिं खगस्थं अनन्तोडुरूपं तदाकारहीनं नमामः सदा वक्रतुण्डं भजामः महत्तत्त्वरूपं प्रधानस्वरूपं अहङ्कारधारं त्रिबोधकारम् अनाद्यन्तमाधं तदाधारपुच्छं नमामः सदा वक्रतुण्डं भजामः सदा कर्मधारः फले स्वर्गदं तम् अकर्म प्रकाशेन मुक्तिप्रदं तं विकर्मादीनायताना आधारभूतं नमामः सदा वक्रतुण्डं भजामः अलोभस्वरूपं सदा लोभधारं जनज्ञानकारं जनाधीशपालं नृणाणां सिद्धिदं मानवं माधवस्तं नमामः सदा वक्रतुण्डं भजामः लतावृक्षरूपं सदा पक्षिरूपं धनादिप्रकाशं सदा धान्यरूपं प्रसूपुत्रपौत्रार्थिनानास्वरूपं नमामः सदा वक्रतुण्डं भजामः खगेशस्वरूपं प्रसादि प्रशस्तं मृगेन्द्रादिबोधं मृगेन्द्रस्वरूपं धराधार हेमान्द्रिमेरुस्वरूपं नमामः सदा वक्रतुण्डं भजामः सुवर्णादिधातुस्तसद्रङ्गसनस्थं समुद्रादिमेघस्वरूपं जलस्थं जले जन्तुमत्स्यादिनाना विभेदं नमामः सदा वक्रतुण्डं भजामः सदा शेषनागादिनागस्वरूपं सदा नागभूषं च लीलाकरं तः सुरारिस्वरूपं च दैत्यादिभूतं नमामः सदा वक्रतुण्डं भजामः परं पाशधारं सदा भक्तपोषं महापौरुषं मायिनं सिंहसनस्थं चतुर्बाहुधारं सदा विघ्ननाशं नमामः सदा वक्रतुण्डं भजामः गणेशं गणेशादिवन्द्यं सुरेशं परं सर्वपूज्यं सुबोधादिगम्यं महावाक्यवेदान्तवेद्यं परेशं नमामः सदा वक्रतुण्डं भजामः अनन्तावतारः सदा पालयन्तं स्वधर्मादिसनस्थं जनं कारयन्तं सुरैर्दैत्यपैर्वन्द्यमेकं समं त्वां नमामः सदा वक्रतुण्डं भजामः तव्यानाशितोऽयं महादैत्यभूपः सुशान्ते धरोऽयं करस्तेन विश्वम् अखण्ड प्रहर्षेण युक्तं च तं वै नमामः सदा वक्रतुण्डं भजामः न विन्द्यन्ति यं वेद वेदज्ञमर्त्या न विन्द्यन्ति यं शास्त्र शास्त्राज्ञ भूपा न विन्द्यन्ति यं योग योगीशकाध्या नमामः सदा वक्रतुण्डं भजामः न वेदा विदुर्यं च देवेन्द्रमुख्या न योगैर्मुनीन्द्रा वयं किमिस्तुमस्य तथा अपि स्वबुद्ध्या स्तुतं वक्रतुण्डं
नमामः सदा वक्रतुण्डं भजामः। एवं स्तुत्वा वक्रतुण्डं स्थिता देवर्ष प्रभो बद्धाञ्जलिपुटा सर्वे तूष्णीं भावेन मादनः। देवानां च मुनीनां च स्तुतिं श्रुत्वा गजाननः उवाच तान् प्रसन्नात्मा हर्षयन् वचनं महत्। वक्रतुण्ड उवाच शृणुध्वं मुनवः सर्वे देवा वे वचनं महत्। भवत्कृतमिदं स्तोत्रं मत्प्रीतेर्वर्धनं भवेत्। अनेन स्तोतियो नित्यं मां तस्य परिपूरये। भोगान्नानां विधां चैव पुत्रपौत्रार्थिसम्पदः यं यमिच्छति तं तं च दास्येऽहं नात्र संशयः। भुक्तिमुक्तिप्रदं चैद्य ब्रह्म भूयकरं भवेत्। नानासिद्धिप्रदं चैव हृदि बुद्धिप्रकाशकं सुरेन्द्रवद्यतां याति यो मां स्तौति तवनेन सह। सहस्रवर्तान्मर्त्यः कारागृहगतं नरं मोच्येनात्र सन्देहो मत्प्रियः सर्वदा भवेत्। अपराधसद्युक्तो यो वैभवति मानवः तस्यापराधसहनं करोमि स्तोत्रपाठतः। एकविंशतिवारं य एकविंशदिनानि वे पठिष्यति सदा तस्मै चिन्तितं प्रददाम्यहम्। एकविंशतिकालोका भवदीर्मर्त्यप्रियात्मकः कृतास्तैर्मां सदैवास्तु स्तुत्वा मुनियोऽखिला। तेन विघ्नविहीनाश्च स्वधर्मरुचयस्तथा भविष्यत महाभागा भुक्तिमुक्तिपदास्तथा। वरं ब्रूत महाभागा येषां यन्मनसि स्थितं तदास्यामि न सन्देह स्तोत्र संतोषितोऽहम्। इति देवऋषिभिः प्रोक्ता वक्रतुण्ड स्तुतिः। श्री गणेशार्पणमस्तु। ओम श्री गणेशाय नमः।